Introduction. My name is Adya Kothari. My mother's name is Geetu Maheshwari and my father's name is Sanjay Kothari. Today I'm going to chant chapter 8. Om Shri Krishnaya Paramatmane Namaha Atha Ashtamodhyayah Akshara Parabrahma Yogaha अर्जुन उवाच किं तद् ब्रह्म किमध्यात्म किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं नीयोऽसि नियतात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतद्भावोद्भवकरः विसर्गः कर्मसन्निधः अधिभूतं शरो भावः पुरुषशातिदैवतम् अधियज्ञोऽहमेवात्र देहे देहमृतां वरा अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति त्यजन् देहम् स याति परमां गतिम् Aprayati. Say correctly, Nana. Aprayati. समद्भावं याति नास्त्रितसंशयम् यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेव इति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च मयि अर्पितमनो बुद्धिः मामेव वैश्यस्य संशयः Sanshayam is correct. Continue. अभ्यासयोगयुक्तेन चेतसा नान्यगामिनां परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणमनुशासितारम् अनोरणीयं समलोस्मरेद्य सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रूहोर्मध्ये प्राणमावेश्य सम्यकं सतं परं पुरुषमुपैति दिव्यं यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्न्याधायात्मनः प्राणम् आश्रितो योगधारणा ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहम् याति नास्त्रित्य संशयम् अनन्यचेताः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्मभुवनां लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां ते होरात्रविदो जनाः अव्यक्ताद्व्यक्तयः सर्वाः प्रभवन्त्यः रागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसन्नके भूतग्रामस एवायं भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्यः रागमे परस्तस्मात् तु भावोऽन्यः अव्यक्तो व्यक्तात् सनातनः यस्य सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः तमाहुः परमां गतिम् प्राप्य नानिवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थः
भक्त्या लभ्यस्त्वनन्यया यस्तानि भूतानि येन सर्वमिदं ततं यत्र काले आवृत्तिं चैव योगिनः प्रयान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिः योगे प्राप्य निवर्तते शुक्लकृष्णे गतिः हेते जगतः शाश्वते मते एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः नैतेष्णति पाद्गजानन् योगे मुख्यसि कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत्पुण्यफलं प्रतिष्ठम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्य ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरपरब्रह्मयोगो नाम अष्टमोऽध्यायः. You have 2-3 places mistakes, Nana. Like letters are not pronounced properly, 2-3 places because of the speed and tension. But Omityekaksharam Brahma, one line is wrong. Tell me again, Omityekaksharam Brahma. ओमित्येकाक्षरं ब्रह्मा व्याहरन् Can you hear मामनुस्मरन् me? ओमित्येकाक्षरं ब्रह्मा व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं याति नास्त्रत्य संशयः Prayatedandeham. याति नास्त्रत्य Sayat. संशयः स याति परमां Not, गतिम्. that's not the correct line, Nana. That's the correct line. Okay. Good. Very good. Your frock is so pretty. Okay. Jai Gurudatta. That's it. Wait until recording stops.